आदित्याग्रभ्यो नमः कृष्णसावर्तमानवेशिन्दमृतञ्जहीनमनिसविदारहीनदेवदानसदानवसन आदित्याग्रभ्यो सारिप्रत्यादिविसहितायनागर्जन्यमानभ्यो ध्यायामि विनीयामि नमस्कारं स्थापयामि शुद्धोर्धेन स्थापयामि पुष्पाणि पोषकधूपं दीपं स्वाहा सुमृतमण्डल्याचमनीयं सदाः पञ्चापदाक्षरनैवेद्यं धूत्वाहनैवेद्यं कुर्याचमनीयं सदाः सत्यविदाङ्गपुष्पाञ्जलिं भुज्यां ब्रह्ममुरारे त्रिपुरान्तकारे भानो शशिभूमिसुताबुधश्च गुरुश्च शुक्र शनिराहुकेतवे सर्वे ग्रहाः सन्ति कराभवन्तु। आदित्याग्रभ्यो नमो नमः नमस्करोमि। ॐ भूर्भुवस्सुवः नमस्ते रुद्रमं नमो नमः नमः। ॐ भूर्भुवस्सुवः रुद्रमं ध्यायामि पार्थनापूर्वकं नमस्करोमि पञ्चामृतोदकेन स्थापयामि शुद्धोदकेन स्थापयामि प्रतिकन्दिघोरपुष्पाणि भूषणधूपं स्वाहा दीपं स्वाहा सुगुरुभुवन्नम्यादिगुरुसंसदाः नैवेद्यसंस्थाप्योक्षरादिसंस्कृतपञ्चामृताक्षरनैवेद्यं भूत्वा नैवेद्यं कुर्यात् सुधाः हस्तिविदाङ्गपुष्पाञ्जलिं गृहीत्वा सन्तम्बदमासनस्थं ससवरमुकुलं पञ्चवक्त्र त्रिनेत्र शूलं वज्रं च खड्गं परशुमपिवरं दक्षहस्ते वहन्तं नागं वासं च घण्टानमरुणसहितं शङ्कुशैः वामभागे नानालङ्कारयुक्तं स्फटिकमणिनिभं पार्वतीशा।